भक्तामर प्रणत मौलिमणि प्रवार अद्यतकं तलितपापतमो वितान सम्यक्करं जिनिपादयुगं युगाद वलम्बनं बहुजले पतितां जनानां यशस्तुता सकलवाङ्मयतत्त्वबोध तद्भूतबुद्धिपटुभिर्लोकनाथ चित्तहरिरुदार तोषकिलमपि तं प्रथमं जिनेन्द्र बुद्ध्या विनापि विबुधाचित्पादपीठ स्तोतुं समुच्यते मति विगतः सहो अलं विहाय जलसंकृतमिन्दुबिम्ब मनः इच्छति जनसहसा ग्रहीतुम् वक्तुं गुणान् गुणसमुदृशशाकुकान्त कस्तेषमासुरगुरुप्रतिमोऽपि बुद्ध्य कल्पासुकालपवनोत्तनापृचक अवातरीतुमलमम्बुनिधिं भुजाभ्य सोऽहं तथापि तव भक्तिवशान्मुनीश कथं स्तवं विगतशक्तिरपि प्रवृत्त विद्यात्मवीरमविचारमृगेन्द्रो न वेति किं निजशिशो परिपालनात्मम् अल्पश्रुतं श्रुतवतां परिहासुराम त्वद्भक्तिरेव मुखरीकुरुते बलानां यत्कोकिलः किल मदो मधुरं विरोति अच्छामृचारुकलिकानिकुरेकहेतु तत्संस्तवने भवसन्तति सन्निबद्धं पापं शणाशयमुपैति शरीरभाजम् आक्रान्तलोकमलिनीलमशेषमाशु चूरांशु भिन्नमेव सागरमन्धकार अत्वेति नाथ तव संस्तवनं मयेद आरभ्यते तनुधियापि तव प्रभावात् चेतो हरिष्यति सतां नलिनीदलेषु मुक्ताफलदुतिमुपैति ननोदबिन्दु आस्तां तव स्तवनमस्तु समस्तदोषं तत्सङ्कथापि जगितां दुरितानि हन्ति दूरे सहस्रकिरणः कुरुते भवैव पद्मकरेषु जलिजानि विकासवानि नास्त्यद्भुतं भुवनभूषणभूतनाथ भूतगुणभुवि भवन्तमभीष्टवन्त तुल्या भवन्ति भवतो ननु तेन किं वा भूत्याश्रितं य इह नास्म करोति दृष्ट्वा भवन्तमनिमेषविलोकनीयं नानात्र दोषमुपयाति जनाशचाक्षु हित्वा पया शशिकरः तुतिदुग्धसिन्धु शरं जलं जलनिधेरसितं कयिष्यत् ये शान्तरागरुचिभिः परमाणुभिः निर्मापिता त्रिभुवनेकुललामभूत तावन्त एव खलु ते प्रणवे पृथिव्यां यत्ते समानमपरं न हि रूपमास्ति वक्त्रं क्व ते वरनरोरगनेतृहारि निःशेषनेजिति जगादृतयोपमानं बिम्बं कलङ्कमलिनं क्व निशाकरस यद्वासरे भवति भानुपलाशुकम्पम् सम्पूर्णमण्डलशशाङ्ककलाकलाप शुभ्रागुणास्त्रिभुवनं तव लङ्घयन्ति ये संस्थास्त्रिदग्धीश्वरनाथमेकं कस्तानिवार्यति सञ्चरतो यथेष्टं चित्रं किमात्र यदि ते त्रिदशाङ्गनाभि नीतं मनागपि मनो न विकारमागं कल्पात् कालमरुता चलिता चलेन किं मन्दरादिशिखरं चलितं कदाचित् निर्धूमवतिरभवजिततेलपूर कृष्णं जगद्भ्रमिदं प्रकटीकरोषि गम्यो न जातु मरुता चलिता चलाना दिवो परस्त्वमसि नाथ जगत्प्रकाश नास्तं कदाचिदुपयासि न राहुगम्य। स्पष्टीकरोषि सहसा युगपजगन्ति नभोदरोदरनिरुद्धमहाप्रभाव तुरातिशायि महिमासि मुनीन्द्रलोके नित्योदयं दलितमोहमहान्धकारं गम्यं नराहुवदनशनवारिदाना विभ्राजते तव मुखाजमनर्भकान्ति विद्योतयति जगत्पूरुषशाङ्कबिम्बं किं शर्वरीषु शशिनः विवस्वता युष्मन्मुखेन्दुदलितेषु तमसुनाथ निष्पन्नशालिवनुशालिनि जीवलोके पार्यकीयजलधरे जलभारनम्रे ज्ञानं यथा त्वयि विभाति कृतावकाशं नैवं तथा हरिहरादिषु नायकेषु तेजस्फुरन्मणिषु याति यथा महात्वं नैवं तु काचित् किरणाकुलेऽपि मन्ये वरं हरिहरादय एव दृष्टा दृष्टेषु येषु हृदयं त्वयि दोषमेति किं वीक्षितेन भवता भुवि येन नान्यः कश्चिन्मनोहरति नाथ भवान्तरेऽपि क्रीणां शतानि शतशो जनयन्ति भूता नान्यासुतं त्वदुपमं जननी प्रसूता सर्वादिशो ददति वाणि सहस्ररश्मि प्राचेव ते जनयति स्वरदंशुजाल त्वमामनन्ति मुनया परमं पुमांस आदित्यवर्णममलं तमसः पुरसा त्वमेव ताम्युगफलव्यजयन्ति मृत्युं नाना शिव शिवपदास मुनीन्द्रपन्थ त्वमभयं विभुमचिन्तमसंख्यमाद्यं ब्रह्माणमीश्वरमनन्तमनङ्गकेतुं योगीश्वरं विदितयोगमनेकमेकं ज्ञानस्वरूपममलं प्रवदन्ति सन्तः बुद्धस्त्वमेव विबुधाचितबुद्धिबोधा त्वं शङ्करोऽसि भुवनत्रयशङ्करः तदासि धीरशिवमार्गविधेर्निधान व्यक्तं त्वमेव भगवन् पुरुषोत्तमोऽसि तुभ्यं नमः श्रीभुवनातिहराय नाथ तुभ्यं नमः शितितलामलभूषणाय तुभ्यं नमः श्रीजगतः परमेश्वराय तुभ्यं नमो जिनभवोदधिशोषणाय को विस्मयोऽत्र यदि नाम गुणैरुशेष त्वं संशितो निरवकाशतया मुनीश दोषैरुपात् विविधाश्रयजातगर्व सपनान्तरे अपि न कदाचिद् वीक्षितोऽसि उच्चैर्शोकतरुसंशितमुन्मयूख मभाति रूपममलं भवतो नितान्तं स्पष्टल्लो सत्किरणमस्ततमोभितान बिम्बं रवेरिव पयोधरबाष्पवति सिंहासने मणिमयूखशिखाविचित्रे विभ्राजते तव वपुः कनकावदात बिम्बं वियद्विलसदंशलतावितानं तुङ्गोदयातिर्शिशिव सहस्ररश्मि कुन्दावदात् चलिचामरुचारुशोभं विभ्राजते तव वपुः उद्यत्य शाकनिशुचिनिर्झरवारिधार मुच्चैस्तटं सुरगिरेरिव शान्तकोमं छत्रत्रयं तव विभाति शशाङ्ककान्ता मुच्चैस्तटं तगतभानुकरप्रतापं मुक्ताफलप्रकरजालविवृतशोभं प्रख्यापयत्रिजगतः परमेश्वरत्वं गम्भीरताररवपूरितदिग्विभाग त्रैलोक्यलोकशुभसङ्गमभूतिदक्ष सधर्मराजजयघोषणघोषकस हे दुन्दुभिध्वनति ते यशसः प्रभाति मन्दारसुन्दरनमेरुसुपारिजाता सन्तानकादिकुसुमोत्करवृष्टिरुद्ध गन्धोदबिन्दुशुभमन्दमरुतपादा दिव्यादिवा पतसि ते वचसा सतीव शृम्भप्रभावलय भूरि विभाविभोष्टे। लोकत्रये दुतिमतां दुतिमाक्षिपन्ति व्रजद्दिवाकरनिरन्तरभूरिसङ्ख्य दीप्त्या जयत्यपि निशामपि सोम सौम्य स्वगपवर्गगममार्गविमार्गणेष्ठ सधर्मतत्त्वकथनकपटुस्त्रिलोक्य दिव्यध्वनिर्भवति ते विशुदात् सर्व भाषा स्वभावपरिणामगुणे प्रयोज्य उन्नीन्द्रहेम नवपङ्कजपुञ्जकान्ति परिल्लसन्नकमयूखशिखाभिराम पादोपदानि तव यत्र जिनेन्द्रदत्त पद्मानि तत्र विभुता परिकल्पयन्ति इत्थं यथा तव विभूतिर्भूजिनेन्द्र धर्मोपदेशनविदो न तथा परर्थ यादृक्प्रभादिनकृतप्रतान्धकार तादृक्कृतो ग्रहगणस्य विकासिनोऽपि द्योत्तन्मदाविलकपोलमूल मतद्भ्रमद्भ्रमरनादविवृतकोपम् ऐरावतावविमुद्दतमापतन्त दृष्ट्वा भयं भवति नो भवदाश्रितानां किन्नेव कुम्भबलदुज्ज्वलशोणितार्थ मुक्ताफलप्रकरभूषितभूमिभाग बद्धकमक्रमगतं हरिणाधिपोऽपि न क्रामतिक्रमयुगाचलसंशितं ते कल्पान्तकालभवनोद्धतवह्निकल्पं दावानलं जलितमुज्ज्वलमुस्फुलिङ्गं विश्वं जिगतमिव सम्मुखमापतन्तं तन्नामकीर्तनजलं प्रमद यत् शीघ्रं रक्तेषणं समदकोकिलकण्ठनीलं क्रोधोदतं फणिनमोत्पणमापतन्तम् अक्रामतिक्रमयुगेण निरस्तशङ्क तन्नामनागदमनीदियस्य पुंस फल्गतुरङ्गजगर्जितवीवनाद माजो बलं बलवतामपि भूपतीना उच्यत्ति वा कर्मयुगशिखापवेद तत्कीर्तनातमैवाशुभिदामुपैति कुन्ताग्रभिन्नगजशोणितवारिवा वेगावतारतरणातुर्योधवीर्य युद्धे जयं विजितदुर्जयजेयपक्ष तत्पादपङ्कजवनाशरणो लभन्ते अम्भोनिधोशुभितभीषणनाकृचक्र पाठीनपीठभयदोर्वणवाडवानो रङ्गस्तरं शिखरस्थितयानपात्रा प्रातं विहाय भवता स्मरा व्रजन्ति उद्भूतभीषणजलोदरभारभुवना शोष्यां दशामुपगताश्रुतजीविताय तत्पादपङ्कजरजोमृतदिग्देह मर्त्या भवन्ति मकरध्वजतुल्यरूपा अपादकण्ठमुरुशङ्खलवेष्टिताङ्ग कालं बृहन्निगडकोटिनिगृष्टजङ्ग तन्नाम मन्त्रमनिशं मनुजा स्मरन्त सद्य स्वयं विगतबन्धभया भवन्ति मतद्दपेन्द्रमृगराजितवानराय सङ्ग्रामवारिधि महोदरबन्धनोत्त तस्याशुनाशुमुपयाति भयं धिये यस्तावकं स्तवमिमं मतिमानधीते श्रोत्रसिजं तव जिनेन्द्रगुणे निबद्धा भक्ता मया रुचिर्वर्णविचित्रपुष्पा तत्ते च नो य इह कण्ठगतामजत तम्मानतुङ्गमभुषा समुपैति लक्ष्मी।